तो आवे भासी चरणाम्बुजयुग्ममीशं अर्हन्ते मुन्नते पदे पदे मा विनम्ये तन्मूर्ति शुद्धदभिषेक विधिं करेसि। अथ पौराणिक देववंदनायां पूर्वाचार्य क्रमण सकल कृच्छार्थम भाव पूजा वंदनस्तव समेतम श्री पंच महागुरु भक्ति परसर काय उत्सर्गम कुर्वेहम। नौ बार नमोकार करें। प्रतिमा जिनस्य संस्नापयन्ति पुरभूत मुखादयष्टा सद्भाव लब्धि समय आदि निमित्त योगा तत्व मुज्ज्वल दिया कुसुमं छिपामि दिव्य पुष्पांजलि छिपामि। श्री का लिखें। श्रीपीठ क्लप्ते विशदाक्षतोदयी श्रीप्रस्तरे पूर्ण शशांक कल्पै श्रीवर्तके चंद्रमसीति वार्तां सत्यापयन्ती श्रियां लिखामि। ओम ह्रीं रं श्रीकारलेखनं करोमि। कनककारणं स्थापयामि परं पीठं जिनस्नाये भक्तिता। ओम ह्रीं परं पीठ स्थापनं करोमि। सुदर्पण पीठ कुंभ तालध्वजा तप निवारक भूषिताग्रे वर्धस्य नंद जय पाठ पदावलेवे सिंहासने जिन भवन्ते श्रयामि। वृष्वादिषु वीरान्तान् जन्माप्तौ जिनचर्चितान् स्थापयाम्यभिषेकाय भक्त्या पीठे महोत्सवम्। ओम ह्रीं श्री धर्मनाथ भवन पांडुशिला पीठे सिंहासने तिष्ठ तिष्ठ तिष्ठ। हे भगवन नमोस्तु नमोस्तु नमोस्तु। चारों दिशाओं में चारों कलश स्थापना करनी है। श्री तीर्थे कृष्ण परवर्य विधौ सुरेंद्र क्षीराब्दिवारे भिरपुरय दुग्ध कुंभं तस्यां दृशानिव विभावयथार्णईयान् संस्थापये कुसुम चंदन भूषिताग्रान् शात कुंभे कुंभोधान क्षीराब्धिस्तोय पूरितान् स्थापयामि जिनस्नाने चंदनादि सुचर्चितान्। ओम ह्रीं चतुष्कोणेषु चतुष्कलश स्थापनं करोमि। अर्घ लीजिएगा। आनंद निर्भर सुर परमादिगानै वादित्रयपुर जय शब्दकला प्रशस्तै उद्गीयमान जगति पति कीर्ति में नाम पीठस्थलीं वसुविधार चरयोलसामि। ओम हृष्पीठिताय जिनाय अर्घम निरपामति स्वाहा। निगडै रपिहीन ताप्ता गत्वापि भक्ति वशदा परमादिदेव त्वं सीय कल्मष गणोन् मतनाय देव शुद्धोदके रविनयामि महाभिषेकम्। ओ ह्रीं श्रीं क्लीं ऐं अर्हं बं मं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय। नमो रते भगवते श्रीमते पवित्रतल्यनविंशति स्वाहा। तीर्थोत्तम भव्यामि सुजन्माप्तान् जनान् सर्वार्थ सिद्धितान्। ओम ह्रीं श्री विश्वादि वीरांतान् जलनिस्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरांतान् जलनिस्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलेन स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलेन स्नापमिति स्वाहा। सकल भुवननाथं तव जनेन्द्रं सुरेन्द्रै रविस्माप्तं स्नातकं स्नापयामः। यदुष्माराबिन्दुरे कुमणा प्रधातु भुक्ति सन्मुक्ति लक्ष्मी। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलेन स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलेन स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलेन स्नापमिति स्वाहा। सुंदर शरीर विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय नमः। जलेन शुभामिति स्वाहा। ओम ह्रीं रम सुगंधित बपु विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम श्वेतरहित विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम मलमूत्ररहित विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम हितमित वचन सहित विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम अतुल्य बल विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम श्वेत रक्त विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम अष्टाधिक सहस्र लक्षण विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम समचतुर्संस्थान विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं वज्र विषम नारसिंहन विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम सुविक्षिता विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम आकाश गमन विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम चतुर्मुख विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम दया दृष्टि विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम उपसर्ग रहित विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं कबलाहार रहित विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं संपूर्ण कला विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम नक्कीस वृद्धि रहित विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम अपलक दृष्टि विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम छाया रहित विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम सर्व भाषा विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं मैत्री भाव विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम दिशा निर्मलता विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम आकाश गमन विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं सर्व ऋतु फलित विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं निर्मल भूमि विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं स्वर्ण कमल विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं सुगंधित पवन विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम जयध्वनि विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं गंधोदक वृष्टि विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम कंटक भूरित विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जलेन जनेन्द्राय नमः। शुभामिति स्वाहा। ओम ह्रीं पंचाक्षर विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जलेन जनेन्द्राय शुभामिति नमः। स्वाहा। ओम ह्रीं धर्म चक्र विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जलेन जनेन्द्राय नमः। शुभामिति स्वाहा। ओम ह्रीं अष्टमंगल विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जलेन जनेन्द्राय नमः। शुभामिति स्वाहा। ओम ह्रीं अशोक वृक्ष विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जलेन जनेन्द्राय नमः। शुभामिति स्वाहा। ओम ह्रीं सिंहासन विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति ओम स्वाहा। ह्रीं भामंडल विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं छत्रत्र विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं रम चतुष्षष्टि चामर विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं पुष्प वृष्टि विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं दुंदुभि विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं दिव्य ध्वनि विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं अनंत ज्ञान विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं अनंत दर्शन विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं अनंत ज्ञान विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं अनंत सुख विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं अनंत बल विशेषण युक्त श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति ओम स्वाहा। ह्रीं अवधि ज्ञान बुद्धि ऋद्धि श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय नमः। जलेन शुभामिति ओम स्वाहा। ह्रीं मन प्रज्ञान बुद्धि ऋद्धि श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं केवल ज्ञान बुद्धि ऋद्धि श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति स्वाहा। ओम ह्रीं बीज बुद्धि ऋद्धि श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति ओम स्वाहा। ह्रीं कोष्ठ बुद्धि ऋद्धि श्री श्रेयांसनाथ श्री मुनिश्वतनाथ जनेन्द्राय जलेन नमः। शुभामिति। स्वाहा। ओम पदानुषाणि बुद्धिर्द्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम सभिन्न स्वरूपतत्व बुद्धिर्द्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम दूरस्वादित्य बुद्धिर्द्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम दूरस्पर्शत बुद्धिर्द्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम दूरघ्राणत बुद्धिर्द्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम दूरदर्शित बुद्धिर्द्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम दूरश्रवणत बुद्धिर्द्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम दसपूर्वित बुद्धिर्द्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम अष्टांग बुद्धिर्द्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय नमः। जलं शुभमति ओम स्वाहा। चतुर्दश बुद्धिर्द्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम प्रज्ञाश्रवण बुद्धिर्द्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम प्रत्येक बुद्धिर्द्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम बाधित बुद्धिर्द्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम अणिमा विक्रयादिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम महिमा विक्रयादिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम लघुमा विक्रयादिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम विक्रयादिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम प्राप्ति विक्रयादिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम पराक्रम विक्रयादिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ईशत विक्रयादिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम भाषित विक्रयादिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम अप्रतिघात विक्रयादिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं अंतर्ध्यान विक्रयादिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं कामरूप विक्रयादिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं नवस्थलगामी चाणिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं जलचाणिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं जंघा चाणिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं फलपुत्र चाणिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं अग्निधूम चाणिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं मेघधारा चाणिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं तंतु चारणिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं ज्योतिष चाणिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं हरं मरुचाणिद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय नमः। जलं शुभमति स्वाहा। ओम ह्रीं उग्रता प्रद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं दीप्तता प्रद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय नमः। जलं शुभमति ओम स्वाहा। ह्रीं दीप्तता प्रद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति ओम स्वाहा। ह्रीं महातप प्रद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। घोर तप्रद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। घोर पराक्रम तप्रद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं घोर ब्रह्मचर्य तप्रद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं मनवचन गायत्री युगल श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं आमर्ष अश्रुद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं छलोषुद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं जल्लोषुद्युक् शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं मल्लोषुद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं विप्रस औषुद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं सर्वोषुद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं मुख निर्विसृद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं दृष्टि निर्विसृद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं आसी विसृद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं दृष्टि विसृद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं क्षीर श्राविषुद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं मधुस्राविषुद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं अमृतस्राविषुद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं सर्पिस्राविषुद्युक् श्री शास्त्राश्रम श्रुताजनेन्द्राय जलं नमः। शुभमति स्वाहा। ओम ह्रीं हरं अक्षिण महानस ऋद्युक्त श्री शास्त्राश्रम श्रुताजनेन्द्राय नमः। जलं शुभमति ओम स्वाहा। ह्रीं अक्षिण महालय श्री शास्त्राश्रम श्रुताजनेन्द्राय नमः। जलं शुभमति स्वाहा। चलिए शांति धारा वाले आ जाओ। ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्रावै द्रावै नमो हृते भगवते श्रीमते। ओम ह्रीं क्रों मम पापम खंडे खंडे जय जय दय दय पच पच पाचे पाचे। ओम नमो रम झम झीं छीं हम शा झम बम रा या शा छां छीं छूं छे छै छों छों छम छा छीं राम ह्रीं ह्रूं ह्रीं ह्रौ ह्रों ह्रं ह्रा द्रां द्रीं द्रावै द्रावै नमो हृते भगवते श्रीमते ठाटा अस्माकं परम पूजाचार्य भगवंत गुरुवर्ष विद्यासागर जी महामुनिंद्र आरोग्यार्थम समस्त संघ स्मराज आरोग्य निरापक समण श्री समय सागर जी योग सागर जी नियम सागर जी सुधा सागर जी समता सागर प्रमाण अक्षर सागर प्रणम सागर वीर सागर महासागर निष्कंप सागर आदि महानिरसागर समस्त मुनिराज आरोग्यार्थम भारतवर्ष में जितने आचार्य मुनियार के संग समस्त आरोग्यार्थम समस्त चतुर्मास साधन संपन्नार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्यसिद्धार्थं सर्वगुणार्थं श्रीमद्भगवतः सर्वक परमेष्टि परम पवित्राय नमो। समस्त शांति अर्थ परिवार श्री शांति भट्टारक पाद प्रसादा सद्धर्म श्रीबलायु आरोग्य ऐश्वर्य विवृद्धिरस्तु सद्धर्म स्वशिष्य परसवर्गः प्रजन्तुनः। ओम वृषभद श्री वर्धमान पर्यंत चतुर्विंशति अरंतु भगवंता सर्वज्ञ परमंगल द्या। समस्त शांति अर्थ परिवार श्रीमुत्र च सिद्धिं तन्वन्तु सद्धर्म कार्य च सिद्धिं प्रच्छन्तुनः। ओम नमोरते भगवते श्रीमते श्रीमत्पास्थितंकराय श्रीमद्रत्नातरूपाय दिव्य तेजमूर्तये प्रभा मंडल मंडिताय द्वादश गण सहितानंद चतुष्टय सहिताय समोषण केवल लक्ष्मी सुविधा अष्टादश दोषताय षट चत्वारिंश गुण सहिताय परमेष्टि परम पविताय सम्यक ज्ञान स्वयं वे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोकमयी व्याप्त अनंत संसार चक्रवर्धनानंत ज्ञान दर्शन भी सुखदाय त्रिलोक शंकराय सत्य ज्ञानाय सद्ब्रह्मणे भरत फड़ा मंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर्संगोप सर्ग विनाशनाय घाति कर्म शंकराय अजराय अस्माकं श्रावक श्रेष्ठ श्रीमान सुभाष जी सरोज रेणु अंजलि आरती आरव कुमम कमल सदैव सानवी आदित्य वर्धन परिवार सोनीपत पूरे परिवार बहुत शुभकामनाएं। इन्होंने प्रथम शांतिधार प्रतिदिन के साथ साथ आज 700 श्रीफल भी चढ़ाने का सौभाग्य प्राप्त किया। पूरे परिवार की शुभकामना। किंजन जैन मनीष जी शाह समस्त परिवार मनाली हार्दिक साहब अभी समस्त परिवार अहमदाबाद किंजन के लिए विशेष विशेष शुभकामना। समस्त कार्य में सफलता, समस्त प्रकार की नौकरी में सफलता। श्रेष्ठ श्रीमान श्रीमती शांति देवी जी डॉक्टर धन कुमार निधि तरल तुभ्यम जन आस्था परिवार ललितपुर निवासना। श्रेष्ठ अरुण कुमार जी कोकिला जी राजुल जी हर्ष जी ममता जी कुशाक जी देशना जी सेठी परिवार रविंद्र अनिशा हर्षल अजमेर लाभी समस्त परिवार के लिए बहुत बहुत मंगल शुभकामना। श्रेयांश जैन प्रिया जैन श्रीश जैन पुणे निवास समस्त परिवार से। अजित कुमार श्रीमती गुणमाला जी सुरभि जी अभिषेक जी भूमिका जी अंकुर जी आशा जी आशीष जी महेंद्र निवास समस्त परिवार से। श्रीमती निर्मला देव जी प्रताप जी रचना जी वीर जी रशिता जी वाटनी हैदराबाद निवास समस्त परिवार से। श्रेष्ठ श्रीमान लिखा नाम अभी महेश संजी शारदा दिलीप जी विनीता जी दीपक जी गौरव जी कल्पना जी धैर्य कुशाक हितकर प्रेक्षा कवि जी अजमेर निवासना समस्त डिलवारी परिवार से। जिनेन्द्र जी प्रेमलता जी रश्मि जी पला जी ऋषभ जी समस्त परिवार के लिए बहुत बहुत मंगल शुभकामना। शांति देवी जी प्यारी देवी जी सुशील जी वैद अरुण जी कविता जी हीरल जी माही जी समस्त मेहता परिवार जयपुर निवासना हीरल के लिए विशेष विशेष मंगलवान शुभकामना। श्रीमती शीला देवी जी डॉक्टर धनकुमार जी निधि जी तरल जी तुभ्यम समस्त आस्था परिवार ललितपुर निवासना। श्रीमती सरिता जी सुमंत जी शिवांगी जी प्रणय जी प्रियंका जी प्रियम जी मालती जी समस्त परिवार मंडला निवासना पूरे वर्ष शुभकामना। श्रेष्ठ श्रीमान सुभाष जी सरोज रणु अंजलि आरती आरो कुमार कमल सदैव सानवी आदित्य परिवार सोनीपत निवासना। वीर सेन जी अनीता जी सौरभ जी प्रियंका जी एस्टन जी वर्धमान जी विवेक जी शिवानी जी समस्त परिवार दिल्ली निवासना। विनय अनु अनिल सब पूरे परिवार के लिए बहुत बहुत ऑस्ट्रेलिया निवासना। डॉक्टर प्रियंका एस्टन जैन सौरभ जैन समस्त परिवार के लिए बहुत बहुत मंगल भावना। वीरसेन जी के समस्त कार्य में सफलता के लिए विशेष मंगल भावना। श्रीमती साधना जी सुनील जी रुचि जी अमन जी निवास जी समस्त परिवार भोपाल निवासना। कुमारी शीनू पुत्री विनोद कुमार राजकुमार जी जैन गुना निवासना। गायक जी राजीव जी संगी जयपुर निवासना। सुगम जी पत्नी रमेश जी जैन अहमदाबाद। छाया जी जैन समिति जी जैन आगरा निवासना। संकेत जी कमल कुमार जी जैन दिल्ली निवासना। सुबह जी दीप्ति जी पूजा जी आंचल जी जैन मुजफ्फर निवास। सोनिया जी प्रियंका जी तारा दी दमोह निवासना। विमला देवी जी कैलाशन जी सृष्टि जी प्रवीण जयंद्र जी पंकज जी सुचि जी अभिषेक समस्त परिवार महावीर प्रसाद जी उमंगलता जी तरुण जी देवेश जी आंचल जी भाभी जी अजमेर निवासना समस्त परिवार से। सुरेश जी कनक जी जैन दीदी अजमेर नारेली निवासना। सुनील सबिता रवि आरती ब्रजेश स्वाति सत्यम साक्षी अपेक्षा रिव्या संस्कृति जैन दमोह निवासना। गिरीश जैन सरला जैन मेरठ निवासना। आशीष जी जैन मेरठ निवासना। प्रकाशन जी करण जी पवन जी मेनका जी श्रेयान जी सरिता जी प्राची जी महक जी तनिषा कृतिका जी दर्शित हर्षित जैन समस्त परिवार अशोक नगर निवासना। पवन जी के लिए विशेष एडवोकेट अशोक कुमार जी जैन अविनाश जी संजय जी स्वीटी जी अजमेर निवासना। सुरेश जी सुशीला जी सुधीर जी संगीता जी सुबोध जी गर्भस्थ शिशु के लिए विशेष मंगला सागर निवासना। प्रभाचंद जी श्रीमती चंद्रकला जी रवि जी नीलम जी विवेक जी रचना जी आदि जी सम्यक जी बाकलीवाल पूरे परिवार के लिए बहुत बहुत शुभकामना मंगल भावना। शुगम चंद जी रजनी सिद्धार्थ जी अनुश्री जी सुमत्रानी जी सागर जी अमीचंद जी जैन सागर निवासना। श्रीमती कांता देवी जी जैन श्रीमती सीमा जी जैन मयंक जैन आयुषी जैन भरत जैन सेठी परिवार नसीराबाद निवास समस्त परिवार के लिए बहुत बहुत मंगल शुभकामना। प्रवीण जैन ज्योति जैन सब परिवार गोटेगांव से। प्रकाश चंद जी हेमंत जी प्रेमलता जी बीना जी गदिया नारेली निवासना। श्रीमती रामदेवी जी अनिल जी ममता जी नेहा जी दिव्यानी शिवानी अमित ऋषभ डिलवारी अजमेर निवासना। डॉक्टर अंजलि जी डॉक्टर अंकुर जैन अभिनीषा जी अरवी जैन सागर आरबीर जी सिंघई परिवार सागर निवासना। श्रीमती मंजुलता जी अखिलेश जी अनुराग जी लकी जी अंकुर जी बजाज परिवार चंदेरी निवासना। अजित कुमार जी गुणमाला जी सुरभि जी अभिषेक जी भूमिका जी अंकुर जी आशा जी आशीष जी मनेन्द्रगढ़ निवासना। श्रीमती निर्मला जी प्रताप जी रचना जी वीर जी अशीता जी पाटनी हैदराबाद निवासना। त्रिलोकचंद जी कांता देवी अशोक जी शकुंतला जी प्रतीक जी मोनिका जी तनुश्री जी रिजुल जी भीलवाड़ा समस्त परिवार के लिए बहुत बहुत शुभकामना। सतीश चंद जी निर्मल कुमार जी वीरेंद्र कुमार जी पंकज जी पूनम जी शालिनी जी अर्चना जी भरत कपिल ऋषभ ऋषुति खुशी आद्या शिवी भक्ति समस्त भडारी परिवार अजमेर निवासना। श्रीमती चूकी देवी जी जैन पदमचंद जी सूर्यकांता जी रवि जी एकता जी राहुल जी दीप्ति जी कुहू जी, पीहू जी, मिष्टी जी, दक्ष जैन समस्त परिवार अजमेर निवासना अभिनंदन जी, आरोग्यार्थम सुनीता जी, नमन जी, अक्षत जी, जोगी जी, रचना जी जैन अजमेर निवासना पूरे परिवार बहुत बहुत शुभकामना। दिवाकर जी, श्रीमती सीमा जी, ऋषभ जी, दीक्षा जी ने अजमेर निवासना श्रीमती नूतन देवी जी, मनीष जी, सरोज जी, अमित जी, सुमन जी, गोल्डी जी, आयुषी जी, आर्यन जी, यश जी, टीकमचंद जी जैन गदिया समस्त परिवार बहुत बहुत शुभकामना पूरे परिवार के लिए। उपस्थित समस्त श्रावकगण, समस्त दिगंबर जैन समाज भारत वर्षना समस्त तीर्थ रक्षक, समस्त गौरक्षक, समस्त विधानकर्ता परिवार से राकेश जी, बबीता जी, मानसी जी, रजत जी, आरके फिल्म समस्त कार्य संपन्न हेतु अजमेर निवासना पूरे परिवार के बहुत बहुत मंगल भावना और शुभकामना प्रेषित करता हूँ। व्याधिम घिनंतु, व्याधिम घिनंतु, व्याधिम घिनंतु। श्री जन अभिषेक पूजन अस्माकं सेवका नाम सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमो रते भगवते प्रक्षिणास्ते दोष कमशाय दिव्य नमः। श्री शांतिनाथाय शांतिकराय सर्वविघ्न प्रनाशनाय सर्वोगम पृथ्वी विनाशनाय सर्वप्रकर छत्रपद्र विनाशनाय सर्वरिष्ट शांतिकराय। ओम राम ह्रीं रूम रवुरासि अवस नमः। मम सर्वविघ्न शांतिम कुरु कुरु मस तुष्टिम कुरु कुरु मस पुष्टिम कुरु कुरु स्वाहा। मम कामम रति कामम बलि कामम क्रोध पापम मेरम च अग्नि वायु भयम सर्व शत्रु विघ्नम सर्वोपसर्गम सर्वविघ्नम सर्वराज भयम सर्वचोर दुष्ट भयम सर्वसिक सिंहादि भयम सर्वग्रह भयम दोष व्याधिम डामरम च सर्व परिमंत्रम सर्व आत्मघातम परघातम च सर्व रोगम कुक्षि रोगम अक्षि रोगम शिरो रोगम जर रोगम हृदय रोगम मधु रोगम कर्ण रोगम फंगस रोगम समस्त रोगम च नरमारिम सर्व महिष मारिम सर्वाश धान विसुत गुलपत्र पुष्प फल मारिम सर्व राष्ट्र मारिम सर्व क्रूर वैताल साकनी डाकनी भयानी सर्व वेदनीयम सर्व मोहिनीयम सर्व वास मारिम। अस्माकं समस्त शांति हारा करता परिवार समस्त तीर्थ रक्षक गौरक्षक परिवार समस्त श्रीफल भेंट करता परिवार समस्त निर्वाण लाडू भेंट करता परिवार से अशुभ करजन दुखानी अशुभ करजन दुखानी अशुभ करजन दुखानी दुष्ट जन कृतान मंत्र तंत्र दृष्टि मिष्टि छल छिद्र दोषान सर्व दुष्ट देव दान अभिन्न नह संयोगिनी कृत दोषान सरष्टकुलीन नाग जनित विस्मयानि परिस्तावर जंगम रसिक सर्पादि कृत दोषान सर्व प्रतिकृत दोषान सत्पाटन विद्वेषन मोहन वशीकरण दोषान। ओम ह्रीं असभ्य श्री दिगंबर जैन ज्ञानोदय तीक्षित नारेली अस्य प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्माण कर सानंद संपन्नार्थम चक्रम विक्रम सत्य तेजो बल सौर वीर शांति पूरे पूरे सर जीवानंदनम सर जनानंदनम सर भव्यानंदनम सर गोकुलानंदनम सर राजानंदनम सर ग्रामनगर खेट करवट मट्टा पत्तन दोणु संभानंदनम सर्वानंदनम कुरु कुरु स्वाहा। यस सुखम त्रिषु लोकेषु व्याधि वृषं वर्जितम अभ्यम चारोग्य शस्त्रस्तु विधेते श्री शांतिरस्तु तथा शिवरस्तु तथास्तु जयोस्तु नित्यम आरोग्यमस्तु तथास्तु। अस्माकं सर्वश्रेष्ठ किंजन जी के लिए बहुत बहुत मंगल भावना और शुभकामना। समस्त कार्य में सफलता के लिए विशेष मंगल भावना करता हूँ पूरे परिवार के लिए। किंजन जी, मनीष जी शाह समस्त परिवार है, मनाल जी, हार्दिक जी, बीरान जी समस्त परिवार अहमदाबाद निवासना, श्रेयान जी, प्रिया जी, श्रीश जी जैन पुणे निवासना, अजित कुमार जी, श्रीमती गुणमाला जी, सुरभि जी, अभिषेक जी, भूमिका जी, अंकुर जी, आशा जी, आशीष जी मनंदगढ़ निवासना, श्रीमती निर्मला जी, प्रताप जी, रचना जी, वीर जी, अशिता जी पाटनी परिवार हैदराबाद निवासना, समस्त परिवार राकेश जी, बबीता जी, मानसी जी, रजत जी, आरके फिल्म अजमेर निवासना, समस्त परिवार महावीर प्रसाद जी, श्रीमती शशि जी जैन जयपुर निवासना, महेश संत जी, शारदा जी, दिलीप जी, विनीता जी, दीपक जी, गौरव जी, कल्पना जी, धैर्य जी, कुशाक हितकर प्रेक्षक अभिषा डिलवारी परिवार अजमेर निवासना, जिनेन्द्र जी, प्रेमलता जी, रश्मि जी, पला जी, ऋषभ जी मेरठ निवासना, समस्त परिवार बहुत बहुत शुभकामना। शांति देवी जी, प्यारी देवी जी, सुशील जी वैद, अरुण कुमार जी, कविता जी हीरल के लिए बहुत बहुत मंगलवान। माही समस्त मेहता परिवार जयपुर निवास, श्रीमती शीला देवी जी, धन्य कुमार जी, निधि जी, तरल जी, तुभ्यम जी, समस्त आस्था परिवार ललितपुर निवासना, श्रीमती सरिता जी, सुमंत जी, शिमांग जी, प्रणय जी, प्रियंका जी, प्रियम जी, मालती जी, मंडला निवासना, समस्त परिवार सुभाष जी, सरोज रेणु, अंजलि, आरती, आरव, कुमार, कमल, सचदेवा, सानवी, आदित्य वर्धमान पार, सोनीपत निवास, बीरसेन जी, अनीता जी, डॉक्टर सौरभ जी, डॉक्टर प्रियंका जी, एस्टन जी, आदि जी, वर्धमान, विवेक, सिमानी, विनोनिका, विनय, अन्नू, ऋषभ जी, समस्त परिवार दिल्ली ऑस्ट्रेलिया निवासना, पूरे परिवार शुभकामना। श्रीमती साधना जी, सुनील जी, रुचि जी, अमन जी, अनिमान जी, समस्त परिवार भोपाल निवासना, अजित कुमार जी, गुणमाला जी, सुरभि जी, अभिषेक जी, भूमिका जी, अंकुर जी, आशीष जी, आशा जी, मनेन्द्र निवासन, श्रीमती निर्मला जी, प्रताप जी, रचना जी, वीर जी, अशिता जी, पाटनी हैदराबाद निवासना, त्रिलोकचंद जी, कांता देवी, अशोक जी, शकुंतला, प्रतीक, मोनिका, तनुश्री, रिजुल भीलवाड़ा निवासना, सतीश चंद जी, निर्मल कुमार जी, बीरेंद्र जी, पंकज जी, पूनम जी, शालिनी जी, अर्चना, भरत, कपिल, ऋषभ, श्रुति, खुशी, आद्या, सीबी, भक्ति, वडारी पर अजमेर निवासना, श्रीमती चूकी देवी जी, पदमचंद जी, सूर्यकांता जी, रवि जी, एकता जी, राहुल जी, दीप्ति जी, कुहू जी, पीहू जी, मिष्टी जी, दक्ष समस्त परिवार अजमेर निवासना, अभिनंदन जी, आरोग्यार्थम सुनीता जी, नमन जी, अक्षय जी, जोगी, रचना, समस्त अजमेर निवासना, दिवाकर जी, सीमा जी, ऋषभ जी, दीक्षा जी, अजमेर निवासना, श्रीमती नूतन देवी जी, मनीष जी, सरोज जी, अमित जी, सुमन जी, गोल्डी, आयुषी, अरिहंत, यश, टीकमचंद जी, समस्त गदिया परिवारस्य अजमेर निवासना, सुरेश जी, कनक दीदी जी, अजमेर नारेली निवासना, सुनील जी, सबिता जी, रवि जी, आरती जी, ब्रजेश जी, स्वाति जी, सत्यम जी, साक्षी, अपेक्षा, रव्य, संस्कृति, दमोह निवासना, गिरीश जी जैन, सरला जी जैन, मेरठ निवासना, आशीष जी जैन, मेरठ निवासना, प्रकाश चंद जी, किरण जी, पवन जी, मेनका जी, श्रान जी, सरिता जी, प्राची जी, महक जी, तनिष्का जी, कृतिका जी, दर्शित जी, हर्षित जी, समस्त परिवार अशोकनगर, एडवोकेट अशोक कुमार जी, शाहबजाज, अविनाश जी, संजय जी, स्वीटी जी, अजमेर निवासना, सुरेश चंद जी, सुशीला जी, सुधीर जी, संगीता जी, सुबोध जी, गर्भस्थ शिशु के लिए बहुत बहुत मंगल, सागर निवासना, प्रभाचंद जी, श्रीमती चंद्रकला जी, रवि जी, श्रीमती नीलम जी, विवेक जी, श्रीमती रचना जी, आदि जी, सम्यक जी, बाकलीवाल परिवार भीलवाड़ा निवासना, सुगम कुमार जी, रजनी जी, सिद्धार्थ जी, अनुश्री, सुमत्रान जी, अमीर चंद जी, सागर निवासना, श्रीमती कांता देवी जी जैन, श्रीमती सीमा जैन, मयंक जैन, आयुषी, भरत, समस्त सेठी परिवार नशीराबाद निवास, प्रवीण जी, ज्योति जी, सपरिवार गोटेगांव निवासना, प्रकाश चंद जी, हेमंत जी, प्रेमलता जी, बीना जी, गदिया नारेली निवासना, श्रीमती रामदेवी जी, अनिल जी, ममता जी, नेहा जी, दिव्यानी, शिवानी, अमित, ऋषभ, डिलवारी परिवार अजमेर निवासना, डॉक्टर अंजलि जी, अंकुर जी, अभिनीशा जी, आरबी जी, आरवीर जी, सिंघई परिवार सागर निवासना, श्रीमती मंजुलता जी, अखिलेश जी, अनुराग जी, लकी जी, अंकुर जी, बजाज परिवार चंदेरी निवासना, उपस्थित समस्त श्रावक शरण, समस्त तीर्थरक्षक, गौरक्षक आदि समस्त परिवार के लिए शुभकामना। तुष्टिरस्तु, पुष्टिरस्तु, समृद्धिरस्तु, कल्याणमस्तु, सुखमस्तु, दीर्घायुरस्तु, कुल गोत्र धन्धानि सदा सन्तु, सद्धर्म श्रीवलायु आरोग्य ऐश्वर्य विवृद्धिरस्तु। ओम ह्रीं श्रीं क्लीं अमरस्य अवसनाद विद्याण वृंतणं ब्रह्म सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं अमरस्य अवसनाद विद्याण वृंतणं ब्रह्म सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं अमरस्य अवसनाद विद्याण वृंतणं ब्रह्म सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं जगत शांतिकराय श्री शांतिनाथन स्वरूपद्रव शांतिं कुरु कुरु स्वाहा। ओम ह्रीं जगत शांतिकराय श्री शांतिनाथन स्वरूपद्रव शांतिं कुरु कुरु स्वाहा। ओम ह्रीं जगत शांतिकराय श्री शांतिनाथन स्वरूपद्रव शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं झीं छीं ग्रों रक्ष रक्ष रिष्टमारक मनुष्यनाथाय नमः। ओम ह्रीं श्रीं झीं छीं ग्रों रक्ष रक्ष रिष्टमारक मनुष्यनाथाय नमः। ओम ह्रीं श्रीं झीं छीं ग्रों रक्ष रक्ष रिष्टमारक मनुष्यनाथाय नमः। आयुर्वल्ली विलासं सकल सुखफलितरसनपं धीरं वीरं सर्वसुत्कीर्तिं सिद्धिं वृद्धिं समृद्धि प्रदत्तोच्चै प्रतापं कान्तिं शान्तिं समाधि भृतता जगन्मामुत्तमां शान्तिधारा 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 सम्पूजकानां प्रतिपालकानामितीन्द्र समान तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञ करोतु शांति भगवत जिनेन्द्र, करोतु शांति भगवत जिनेन्द्र, करोतु शांति भगवत जिनेन्द्र। बोलो श्री शांतिनाथ भगवान की जय। आग बंद सदा भाव सहित सिर नाय, कहूँ कांड निर्वाण की भाषा सुगम बनाए। अष्टापद आदि सुर स्वामी बांस पूज चंपापुर नामी, नैमिनाथ स्वामी गिरनार बंदो भाव भगत योरधार, चरम तिथंकर चरम सरी पावापुर स्वामी महामी, शिकार समेत जिनेश्वर बीस बाबू सहित बंदो निसरी, वरदत्ता दुर इंद मुनि सायर दत्ती आदि गुण नगर तार बर मुनि उड़ कोड़ी, बंदो बाबू सहित कर जोड़ी, श्री गिरनारी शिखर विख्या कोड़ी 72 और 16, सांब प्रबंध कुमार दुबोय अनिरुद्ध आदि नमूत सुपाय, रामचंद्र की सित दुई लाड़ नरिंद आदि गुण दे, 5 कोड़ी मुनि मुक्ति मजा पावा गिरि बंदो निर्धा, पांडवती निधा राज 8 कोड़ी मुनि मुक्ति पया, श्री शत्रुंजय गिर केसी भाव सहित बंधो निषदि, जे बल बद्ध मुकति में गए 8 कोड़ी मुनि और वै, श्री गज पंत शिखर सुविसा तिनके चरण नमो तिहुका, राम हरो सोगे में सुड़े गव गवाक्य नील महाने, कोड़ी 99 मुक्ति पया तुंगिर बंधो धरिये ध्यान, नंगे अनंग कुमार सुजा 5 कोड़ी अरु अर्ध पेमा, मुक्ति गए सोना गिरसी ते बंदो त्योवनपति, रावण के सुत आदि कुमार मुक्ति गए री बाट सा, कोटि 5 अरु लाख 50 ते बंदो धरि परम होला, रेवा नदी सिद्ध वर को पश्चिम दिशा देह जय छो, दय चक्की 10 काम कुमार उड़कोड़ी बंदो भवपार, बड़वानी बड़ नयन सुचा दक्षिण दिशि गिर चोल होता, इंद्र जीत अर कुंभ जुकर्ण ते बंदो भव सागर तण, श्रवण बाद्य आदि मुनिचा पावा गिरि बरस कर मजा, चेलना नदी तीर के पा मुक्ति गए बंदो नित्यता, हल होड़े फड़ ग्रामी अनो पश्चिम दिशा दण गुरु गुरुदत्तादि मुनीश्वर जहाँ, मुक्ति गए बंदो नित तहाँ। बाल महाबाल मुनि दो नाग कुमार मिलित हो। श्री अष्टापद आदि श्री अष्टापद मुक्ति मजा ते बंदो नित सुरस सभा। अजलापुर की दिश ऐसा तहाँ मेणगिरी नाम प्रभा। 3.5 कोड़ि मुनिराय तिनके चरणों नमो चितला। पंचस्थल बन के डिग हो पश्चिम दिशि कुंत गिर सो। कुलभूषण दिश भूषण ना तिनके चरण करुण प्रणाम। जसरथ राजा के सुत कहे देश कलिंग 500 लय। कोटि सा भैया बंदन करे का। जय निर्वाण कांड गुणमाल जय निर्वाण कांड गुणमाल जय निर्वाण कांड गुणमाल। चलिए अपन सब भावों से अपनी आंखों को बंद करते हैं और शंभेश शिखर के उस संकुल कोट पर जहाँ से 96,96,09,542 मुनिराजों ने चतुर्थ काल में मोक्ष प्राप्त किया, उन समस्त मुनिराजों के साथ साथ श्रेयांशनाथ भगवान के चरणों में बारंबार नमोस्तु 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 भगवान। और ठीक वहीं से 90 अंश का कोण बनाएं और ठीक सिद्ध शिला 90 अंश के कोण, उसी सिद्ध 90 अंश के कोण पर विराजमान है सिद्ध भगवान श्री श्रेयांशनाथ सहित अनंत अनंत सिद्ध भगवान, उन सबके चरणों में नमोस्तु करते हैं। सावन के महीने में शीतल से गम हुई, ओ ह्रीं देवादिदेव 1008 श्री श्रेयांशनाथ जनेन्द्राय संकुलकोट श्री शंभे शिखर से मोक्ष मंगल मंडिताय अनर्घ पद प्राप्ताय अर्घम लाड़ो समर्पयामि ते स्वाहा। टेबल पर स्वाहा, साथ में थोड़ा सा अर्घ भी, दो दो दाने चावल के भी। ओम ह्रीम अरम दति मुनीन्द्राय अर्घ पद प्राप्त अर्घम निर्पाम ते। ओम अर्घम निर्पामति स्वाहा। ओम ह्रीं चतुर्दश मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं पंचदश मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं षोडश मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं सप्तदश मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं अष्टादश मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं एकोनविंशति मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं विंशति मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं एकविंशति मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं द्वाविंशतितम मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं त्रिविंशतितम मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं चतुर्विंशति मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं पंचविंशतितम मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं षड्विंशति मुनीन्द्राय अर्घ प्राप्त अर्घम तम मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं त्रयत्रिंशतम मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं चतुर्दशम मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं पंचत्रिंशम मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं षट्त्रिंशत् मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं सप्तत्रिंशत् मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं अष्टत्रिंशतम मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं एकचत्वारिंशतम मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं द्विचत्वारिंशतम मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं त्रिचत्वारिंशतम मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं चतुश्चत्वारिंशत् मुनीन्द्राय ओम ह्रीं षट्चत्वारिंशत् मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं सप्तचत्वारिंशत् मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं षट्चत्वारिंशत् मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं एकोनपञ्चाशत् मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं पंचशतम मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। 50 हो गए। शतम मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं द्विपञ्चशतं मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं त्रिपञ्चशतं मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं चतुःपञ्चशतं मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं पंचपञ्चाशतं मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं षट्पञ्चाशतं मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं सप्तपञ्चाशतं मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं अष्टपञ्चाशतं मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं एकोनषष्टिशतं मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं षष्टितम मुनीन्द्राय अर्घ प्राप्त स्वाहा। ओम ह्रीं अष्टतम मुनीन्द्राय अर्घम निर्पामति स्वाहा। ओम ह्रीं एकोनसप्तति मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं सप्तति मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं एकसप्तति मुनीन्द्राय स्वाहा। ओम ह्रीं त्रिसप्तति मुनीन्द्राय अर्घ प्राप्त अर्घम निर्पामति स्वाहा। ओम ह्रीं चतुस्सप्तति मुनीन्द्र अनुप्रप्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं पंचसप्तति मुनीन्द्र अनुप्रप्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं षट्सप्तति मुनीन्द्र अनुप्रप्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं सप्तसप्तति मुनीन्द्र अनुप्रप्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं सप्तशीति तम मुनीन्द्र अनुप्रप्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं अष्टाशीति तम मुनीन्द्र अनुप्रप्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं एकोननवति मुनीन्द्र अनुप्रप्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं नवति तम मुनीन्द्र अनुप्रप्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं एकानवति मुनीन्द्र अनुप्रप्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं द्विनवति मुनीन्द्र अनुप्रप्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं त्रिनवति ओम ह्रीं सततम मुनीन्द्राय अनर्घ पद प्राप्त अर्घम निर्पाहन्ति। स्वाहा। मुनीन्द्राय अनर्घ पद प्राप्त अर्घम निर्पाहन्ति। स्वाहा। ओम ह्रीं द्वाधिशतक मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं त्र्यधिशतक मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं चतुर्दश शतक मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं पंचाधिक शतक मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं षटाधिक शतक मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं शताधिक शतक मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं अष्टाधिक शतक मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं नवति शतक मुनीन्द्र प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं दशाधिक शतक मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं एकादश शतक मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं दशद्विधिक शतक मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। शत मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं षोडाधिक तक मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं सप्तदश अधिक शतक मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं अष्टादश अधिक शतक मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। एकोनविंशति शत अत्यधिक शतक मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं विंशत्यधिक शतक शत मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं एकविंशति अधिक मुनीन्द्र शत मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं द्वाविंशति अधिक शतक मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं त्रयोविंशति शतक मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं चतुर्विंशति अधिक मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं द्विषष्टि अधिक मुनीन्द्र प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं त्रिषष्टि अधिक शत मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं चतुष्षष्टि अधिक शत मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं पंचषष्टि अधिक शत मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं षट् अधिक शत मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं सप्तषष्टि अधिक मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं अष्टषष्टि अधिक सप्त मुनीन्द्र अनर्घ प्राप्त अर्घम श्रीफल नहीं क्या। ओम ह्रीं एक सप्त अधिक सप्त मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं द्वि सप्त अधिक सप्त मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं त्रिसप्त अधिक सप्त मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं चतुस्सप्त अधिक सप्त मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं पंचशत अधिक सप्त मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं षट् पंचाधिक सप्त मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं सप्त सप्त अधिक सप्त मुनीन्द्र अनर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं एकोन अष्ट सप्ताधिक मुनीन्द्र सत मुनीन्द्र अर्घम निर्पाहन्ति। ओम ह्रीं एकोन शीताधिक सत मुनीन्द्र अर्घ प्राप्त अर्घम निर्पाहन्ति। प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं द्वादश अधिक मुनीन्द्र सत मुनीन्द्र अर्घम निर्पाहन्ति। ओम ह्रीं त्रयशीताधिक सत मुनीन्द्र अर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं चतुर्शताधिक सत मुनीन्द्र अर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं पंचाशताधिक सत सत मुनीन्द्र अर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं षट्याधिक सत मुनीन्द्र अर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं सप्ताधिक सत्याधिक मुनीन्द्र श्री शतक मुनीन्द्र अर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं अष्टाधिक सप्त सत मुनीन्द्र अर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं एकोनवत्यधिक सत मुनीन्द्र अर्घ प्राप्त अर्घम निर्पाहन्ति। नवशुद्ध मुनीन्द्र अर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं त्रिनवत्यधिक सत मुनीन्द्र अर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं चतुरधिक सत मुनीन्द्र अर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं पंचनवत्यधिक सत मुनीन्द्र अर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं षट्नवत्यधिक सत मुनीन्द्र अर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं सप्तनवत्यधिक सत मुनीन्द्र अर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं अष्टनवत्यधिक सत मुनीन्द्र अर्घ प्राप्त अर्घम निर्पाहन्ति। ओम ह्रीं नवनवत्यधिक सत मुनीन्द्र अर्घ प्राप्त अर्घम निर्पाहन्ति। 200 वार्ग। ओम ह्रीं द्वैशतत मुनीन्द्राय अनर्घ पद प्राप्त अर्घम निर्पाहन्ति स्वाहा। 200 हो गए जिनका। सप्तचत्वारिंशदधिक तत् शतद्विमुनिर्घं पान्ति स्वाहा। ओम अष्टचत्वारिंशदधिक शतद्विमुनिर्घं पान्ति स्वाहा। ओम नवचत्वारिंशदधिक शतमुनिर्घं पान्ति स्वाहा। ओम पंचादशाधिक शतद्विमुनिर्घं पान्ति स्वाहा। ओम एकपञ्चाशदधिक शतद्विमुनिर्घं पान्ति स्वाहा। ओम द्विपञ्चाशदधिक शतद्विमुनिर्घं शतमुनिर्घं पान्ति स्वाहा। ओम अष्टपञ्चाशदधिक शतमुनिर्घं पान्ति स्वाहा। ओम नवपञ्चाशदधिक शतमुनिर्घं पान्ति स्वाहा। ओम षट् धिक् 7 2 मुनिदेवनार्घ्यं भवन्ति स्वाहा। ओम 1 6 धिक् 7 मुनिदेवनार्घ्यं भवन्ति स्वाहा। ओम 2 6 धिक् 7 मुनिदेवनार्घ्यं भवन्ति स्वाहा। ओम रम 3 6 धिक् 7 त्रिमुनिदेवनार्घ्यं दर्पान्ति स्वाहा। ओम रम 2 धिक् 7 त्रिमुनिदेवनार्घ्यं दर्पान्ति स्वाहा। ओम रम 3 धिक् 7 त्रिमुनिदेवनार्घ्यं दर्पान्ति स्वाहा। ओम 4 धिक् 7 त्रिमुनिदेवनार्घ्यं दर्पान्ति स्वाहा। ओम रम 5 धिक् 7 त्रिमुनिन्द्रब्रह्मणार्घं नपान्ति स्वाहा। ओम षडधिक सत् त्रिमुनिन्द्रब्रह्मणार्घं नपान्ति स्वाहा। ओम सप्ताधिक सत् त्रिमुनिन्द्रब्रह्मणार्घं नपान्ति स्वाहा। ओम अष्टाधिक सत् त्रिमुनिन्द्रब्रह्मणार्घं नपान्ति स्वाहा। ओम नवदाधिक सत् त्रिमुनिन्द्रब्रह्मणार्घं नपान्ति स्वाहा। ओम दशाधिक सत् त्रिमुनिन्द्रब्रह्मणार्घं नपान्ति स्वाहा। ओम 11 सत् त्रिमुनिन्द्रब्रह्मणार्घं नपान्ति स्वाहा। मुनिन्द्रब्रह्मणार्घं नपान्ति स्वाहा। ओम 14 सत् त्रिमुनिन्द्रब्रह्मणार्घं नपान्ति स्वाहा। ओम 15 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 16 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 7 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 8 सत् सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 9 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 20 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 21 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 22 सत् मुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 23 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 24 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 25 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 26 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 27 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 28 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 29 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 30 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 31 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 40 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 35 सत् मुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 36 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 37 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 38 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 39 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 40 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 41 स्वाहा। ओम 47 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 48 3 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 49 सत् त्रिमुनिन्द्र अर्घं नपान्ति स्वाहा। ओम 15 सत्।